नमस्कारः। नमस्कारः। भावेश आगच्छतु। सर्वकुशलं वा? सर्वं कुशलं वा? उपविष्टु, जलं स्वीकरोतु। धन्यवादः। चायं कॉफी वा? किमपि मास्तु, इदानीं भोजनम् आवश्यकम्। भोजनं सिद्धमेव अस्ति, आसनं ग्रहणं करोतु। कृपया परिवेशयतु। भोजने किं किम् अस्ति? भोजने व्यञ्जनम् अस्ति, रोटिका अस्ति, मोदकः अस्ति, औले अस्ति, ओदनम् अस्ति, दालचम्प अपि अस्ति। तर्हि शीघ्रं ददातु। स्वीकरोतु। लवणम् आवश्यकं वा? आमः तक्रं किञ्चित् तक्रम् अपि आवश्यकम्। स्वीकरोतु। एकं मोदकः अपि अस्ति, स्वीकरोतु। धन्यवादः। एका रोटिका ददातु। अपि अस्ति, आवश्यकं वा? मास्तु, इदानीम् ओदनम्